हनुमत्सूक्तम्। श्रीमान् सर्वलक्षणसम्पन्नो जयप्रदः सर्वाभरणभूषित उदारो महोन्नत उष्ट्रारूढः केसरी प्रियनन्दनो वायुतनूजो यथेच्छं पम्पातीरविहारी गन्धमादन सञ्चारी हेम प्राकाराञ्चित कनक कदलीवनान्तरनिवासी परमात्मा मकरी साप विमोचनो हेमवर्णो नानारत्नखचिताम् अमूल्यतरां मेखलां च स्वर्णोपवीतम् कौसेयवस्त्रं च बिभ्राणः सनातनौ महाबलाप्रमेय प्रतापशाली रजतवर्णः शुद्धस्फटिकसंकासः पञ्चवदनः पञ्चतलनेत्रः सकल दिव्यास्त्रधारी श्रीसुवच्चलारमणो महेन्द्राध्यष्टदिक्पालकत्रय स्त्रिंसद्गीर्वाण मुनिगन्धर्वयक्षकिन्नर पन्नगासुरपूजित पादपद्मयुगलो नानावर्णः कामरूपः कामचारी योगी ध्येयः श्रीहनुमान् आञ्जनेयः विराड्रूपी विश्वात्मा पवननन्दनः पार्वतीपुत्रः ईश्वरतनूजः सकलमनोरथान्नो ददातु। सर्वे जनाः सुखिनो भवन्तु।